శివానంద లహరి 11 నుంచి 15 శ్లోకం వరకు. వటుర్వా గేహీ వా యతిరపి జటీ వా తదితరో నరో వా యః కశ్చిద్ భవతు భవ కిం తేన భవతి యదీయం హృత్పద్మం యది భవదధీనం పశుపతే త్వదీయస్వం శంభో భవసి భవభారం చ వహసి. गुहायां गेहे वा बहिरपि वने वाद्रिशिखरे जले वा वह्नौ वा वसतु वसतेः किं पदफलं सदा यस्यैवान्तःकरणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी च स सुखी असारे संसारे निजभजनदूरे जडधिया भ्रमन्तं मामन्दं परमकृपया पातुमुचितं मदन्यः को दीनास्तव कृपण रक्षाति निपुणः स्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः त्वयैव क्षन्तव्याः शिव मदपराधश्च सकलाः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः उपेक्षा नो चेत् किं न हरसि भवध्यानविमुखां दुरासा भूयिष्ठां विधिलिपिमशक्तो यदि भवान् शिरस्तद्वैतात्रं न खलु सुवृत्तं पशुपते कथं वा निर्यत्नं करनखमुखैनैव लुलितम्